श्री गुरुभ्यो नमः। सर्वेभ्यः सुप्रभातम्। श्री योगेन चित्तस्य पापेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तम परं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्मयन्नबन्धाय साविद्याय विमुक्तये आयासाय हरि ओम। श्रूयते वा श्रूयते कट्कट् भवति भवतां ध्वनिः मातुश्री? श्रूयते वा? आम्, मम ध्वनिः श्रूयते खलु? आम् महोदय, श्रूयते। श्रीगुरुभ्यो नमः। प्रणामाः सर्वेभ्यः। ह्यः अस्माभिः किं चिन्तनं कृतम् इति चेत् अस्माभिः सिद्धान्तिभिः यद् विवृतोपदेशस्य प्रयोजनम् उक्तम् आसीत्, तत् केवलं प्रयोजनं तावदेव न, इतोपि प्रयोजनान्तरमपि वर्तते इति साधयितुम् एकदेशिनः वार्तिकं चिन्तितं। तत्र दीर्घकृतवचने च संवृतनिवृत्त्यर्थः इति। यत्र ह्रस्वकारस्य स्थाने दीर्घः वा प्लुतः वा विधीयते तत्र स्थानिनः संवृतत्वात् आदिश्यमानयोः दीर्घप्लुतयोरपि संवृतत्वं स्यात्। अतः तन्मा भूत् इति कृत्वा किं कर्तव्यम्? अकारस्य वृतोपदेशः कर्तव्यः वार्तिकेन इति पूर्वपक्षिणा आक्षेपः कृतः आसीत्। यथा वृक्षाभ्यां देवदत्ता इत्यादिषु दोषापत्तिः इति कृत्वा। अतः तत्र अस्माभिः सिद्धान्तिभिः समाधानमपि दत्तं, नास्ति तत्र दोषः भवितुं नार्हति। यतः दीर्घः वा अप्लुतः वा संवृतः नैव वर्तते, विवृतावेव वर्तेते इति कृत्वा आदिश्यते, तयोः एव आदेशः भवति। तस्मात् वार्तिकेन पुनः किं न कर्तव्यमस्ति? वृतोपदेशः न कर्तव्यः इति एतावत् चिन्तनं कृतम्। तत्र एकः आक्षेपः अपि कृतः आसीत् प्रतिपकारेण। स्थाने तावत् संवृतः वर्तते, आदिश्यमानौ यौ दीर्घप्लुतौ तौ तु विवृतौ, तर्हि सावर्ण्याभावात् कथं ह्रस्वकारस्य स्थाने दीर्घप्लुतयोः आदेशः इति चेत् तत्र ज्ञापकात् लिङ्गात् एव अतो दीर्घो यञि पुनश्च अतो रोरोपितादप्लुते इति ज्ञापकमस्ति इति कृत्वा ज्ञापकेन यद्यपि स्थाने संवृतः आदेशयोः विवृतत्वं तथापि इत्युक्ते प्रयत्नभेदादपि आदेशः भवितुमर्हति इति एतावत् चिन्तनं कृतम्। एतावत् स्पष्टमस्ति खलु? आम् महोदय, स्पष्टम्। अग्रे गच्छामः। अत्र प्रश्नाः सन्ति वा? नास्ति। पठन्ति वा अग्रिमम्? अधुनापि सः एकदेशी स्वस्य यद् तेन प्रयोजनमुक्तं तत् साधयितुं पुनः प्रयत्नं करोति। साधयितुं वार्तिकान्तरं पुनः आरभते। स्थाने प्रकल्पये देतावनुस्वारो यथायणम् इति। पठन्ति वा? आम् महोदय। हा। स्थाने प्रकल्पयेत् एतावनुसारौ यथा यणम्। संवृतः स्थाने संवृतौ दीर्घप्लुतौ प्रकल्प्येत् अनुस्वारो यथा यणम्। तद् यथा संयन्ता संवत्सरः यल्लोकं तल्लोकमिति। अनुस्वारः स्थाने यणम् अनुनासिकं प्रकल्पयति। इदानीं यः स्थानी वर्तते
प्रकृते स्थानी कः? षष्ठी प्रकृतिस्थाने अत्र अकारः एवं संवृतः ह्रस्वकारः। अकारः। संवृतः अकारः। संवृतः अकारः। तर्हि सः यः संवृतः अकारः स्थानी, सः दीर्घप्लुतमपि संवृतमेव प्रकल्पयति। किमर्थम् इत्युक्ते स्थानिनः संवृतत्वात्। यथा अस्माभिः यणादेशः, इदानीम् अनुस्वारस्य स्थाने यदा अस्माभिः यणादेशः क्रियते, यथा इदानीम् उदाहरणं तैः दत्तमस्ति, संयन्ता इति अस्ति। संयन्ता इति स्थिते तत्र अनुस्वारस्य स्थाने यदा यणादेशः क्रियते, अनुस्वारस्य स्थाने यदा यणादेशः क्रियते, तदा यः अनुस्वारः सः अनुनासिकः खलु। आम्। तर्हि स्थानी अनुस्वारः अनुनासिकः इति कृत्वा स्वस्य स्थाने आदिश्यमानः यः यण्वर्णेषु यकारः तम् अनुनासिकमेव प्रकल्पयति। आम्। सत्यं खलु? न तु सत्यम्। अननुनासिकम्। तर्हि आम्। तत्र यथा अनुस्वारः अनुनासिकः इति कृत्वा स्वस्थाने आदिश्यमानं यणम् अनुनासिकं प्रकल्पयति, तद्वदेव अत्र प्रकृतेऽपि यः स्थानी संवृतः अकारः सः स्वस्थाने आदिश्यमानं दीर्घप्लुतमपि संवृतमेव प्रकल्पयति। सम्यक् वा? अवगतं वा? अत्र कथं भवति महोदये? अत्र अनुनासिका तु अत्र केवलं यकारयोर्मध्ये केवलम् अनुनासिकभेदः एव अस्ति। अत्र अन्यः भेदः कोऽपि नास्ति किल? तर्हि सावर्ण्यं तु भवति, तस्मात् कारणात् अत्र अत्र स्थाप्येत, एवम् इदं स्थीयेत समाधानं अत्र। दीयते। भवत्या यद् उच्यमानमस्ति हम्म। तदेव अस्माभिः समाधानत्वेन स्वीक्रियते। अस्तु अस्तु। सः किम् एकदेशि किं चिन्तयति इत्युक्ते सः एतावत् केवलं चिन्तयति तत्र किमिति, इदानीम् अनुस्वारः अनुनासिकः अस्ति इति कृत्वा सः यथा तस्य स्थाने आदिश्यमानः यः यण्वर्णः तम् अनुनासिकमेव प्रकल्पयति, अनुनासिकः एव सः आदिश्यते तत्र। तर्हि तथैव अहम् अत्रापि करोमि। किं करोमि? स्थानी संवृतः वर्तते, अतः आदिश्यमानः यः दीर्घकृतः तस्यापि संवृतमेव अहं संवृतस्यैव आदेशं करोमि इति एतावत् केवलं चिन्तयति सः। अस्तु। सम्यक् वा? सर्वत्रापि एवं समानं तत्र उदाहरणानि दर्शितानि, संयन्ता, संवत्सरः, यल्लोकं तल्लोकम् इत्यादिषु सर्वत्रापि अनुनासिकः एव आदेशः क्रियते। तर्हि इदानीम् अत्रापि तथैव भवितुम् अर्हति खलु इति सः किं करोति? स्वस्य किम् इत्युक्ते क्षम्यतां, यः अकारः वर्तते संवृतः तस्य स्थाने संवृतयोः एव दीर्घकृतयोः आदेशः भवति इति साधयितुं गच्छन् इदानीं। सम्यक् वा? तर्हि तत्र अस्माभिः समाधानं दीयते इदानीम् अग्रे निराकरणभाष्यम् इति आरभ्यते। पठन्ति वा? अत्र विषम उपन्यासः। हरि ओम्। पठ्यमानं वा? यदि पठ्यमानं तर्हि मह्यं न श्रूयमाणम्। मम ध्वनिः श्रूयते वा? श्रूयते। विषमः उपन्यासः। युक्तं यत् सततस्तत्र प्रक्लुप्तिर्भवति। सन्ति हि यणः सानुनासिकाः निरनुनासिकाश्च दीर्घप्लुतौ पुनः नैव लोके न च वेदे संवृतौ स्तः। कौ तर्हि विवृतौ यौस्तस्तौ भविष्यतः। इदानीं पश्यन्तु, तैः तेन पूर्वपक्षिणा किम् उक्तम् इत्युक्ते, पूर्वपक्षिणा एकः दृष्टान्तः दर्शितः, यथा संयन्ता इत्यादिषु तथा अत्र इति खलु। तत्र यथा तथा अत्र इति सः दृष्टान्तं दर्शयन् अस्ति, परन्तु सः दृष्टान्तः प्रकृते न युज्यते।
किमर्थम् इति चेत् तत्र संयन्ता इत्यादिषु अनुस्वारः यः वर्तते तस्य स्थाने आदिश्यमानः यः यण्वर्णः तस्य यण्वर्णस्य भेदद्वयमस्ति। किं भेदद्वयम्? वक्तुं शक्यते वा? यः अनुस्वारस्य स्थाने आदिशते यण्वर्णः तत्र भेदद्वयं। यण्वर्णः यकारः यः सः अनुनासिकः अपि अस्ति निरनुनासिकोऽपि अस्ति। श्रूयमाणं खलु? आम् आम् महोदय। आम् आचार्य। ज्ञातं वा तर्हि भेदद्वयं किमिति ज्ञातं वा? ये यण्वर्णाः आम् ते यकारः अनुनासिकः अपि अस्ति निरनुनासिकोऽपि वर्तते। भेदद्वयमपि अस्ति तत्र इति कृत्वा अत्र संयन्ता इत्यत्र यः अनुस्वारः सः अनुनासिकः इत्यस्मात् तस्य स्थाने अनुनासिकः यः यण्वर्णः यकारः तस्य आदेशः भवितुम् अर्हति तत्र, यतः सः वर्तते इति कृत्वा। आम् सम्यक् वा? परन्तु प्रकृते इदानीं यः स्थानी अकारः संवृतः तस्य स्थाने वयं संवृतयोः दीर्घकृतयोः आदेशं कर्तुं न शक्नुमः, यतः नैव स्तः ते इति कृत्वा। आम् दृश्यमाणं वा? तत्र संयन्ता इत्यादिषु भेदद्वयम् अस्ति इति कृत्वा स्थानिनः अनुनासिकत्वात् आदेशोऽपि अनुनासिकः भवितुमर्हति, यतः अनुनासिकः आदेशः वर्तते इति कृत्वा। सम्यक् वा? सत्यम्। परन्तु प्रकृते तथा नास्ति। संवृतः दीर्घः वा प्लुतः वा नैव वर्तते इति कृत्वा कथं वा तस्य आदेशः? प्रकल्पनं कस्य आम् भवितुमर्हति? विद्यमानस्य एव प्रकल्पनं भवितुमर्हति, न तु अविद्यमानस्य। सम्यक् सत्यम्। वा? तर्हि भवान् यद् इदानीं दृष्टान्तं दर्शयन् अस्ति सः दृष्टान्तः प्रकृते न युज्यते इति अस्माभिः सिद्धान्तिभिः समाधानं दीयते। स्पष्टं वा? एकवारं पङ्क्तिं पठामि, यदि समन्वयः न भवति चेत् प्रष्टुं शक्यते। विषमः उपन्यासः युक्तं यत् सतः तत्र प्रक्लिप्तिः भवति। यद् विद्यते तस्य विद्यमानस्यैव प्रकल्पनं भवितुमर्हति, न तु अविद्यमानस्य। सन्ति हि यणः सानुनासिकाः निरनुनासिकाश्च। सम्यक् वा? अस्तु। दीर्घप्लुतौ पुनः पुनः नैव लोके न च वेदे संवृतौ स्तः। तर्हि नैव स्तः चेत् तस्य प्रकल्पनमपि भवितुं नार्हति, यतः विद्यमानस्यैव प्रकल्पनं भवितुमर्हति इति उच्यते। सम्यक् वा? सत्यम्। कौ तर्हि स्तः इति चेत् विवृतौ यौ स्तः तौ भविष्यतः। तर्हि विद्यमानौ तावत् विवृतावेव इति कृत्वा यौ विवृतौ विद्येते तयोः एव तत्र आदेशः भवति इत्यस्मात् पुनः किं न कर्तव्यमस्ति? दीर्घप्लुतविधानार्थम् अकारस्य विवृतोपदेशः न कर्तव्यः इति समाधानं दीयते अस्माभिः। इदं प्रयोजनं भवितुं नार्हति इति निराकरणं कृतम्। स्पष्टम्? स्पष्टं। तर्हि स्थानी यद्यपि स्थानी संवृतः अस्ति, आदेशः विवृतः अस्ति, तथापि सम्भवति। एवमेवम् आदेशः भवितुमर्हति। आदेशः भवितुम् अर्हति। अस्तु। एवमेवम् तर्हि स्थानेन्तरतमः अत्र तर्हि किं करोति महोदय? तत्र प्रयोजनम् अत्र सावर्ण्यं आमाम्। न भवति किल? तर्हि स्थानेन्तरतमः कथम्? अग्रे अस्ति, अत्रैव अग्रे इदानीम् आगच्छति। अत्रैव अस्तु अग्रे अस्ति। अस्तु। अग्रिमं पठन्ति वा? प्रदीपे अस्तु, अहमेव इदम् उक्त्वा समापयामि। तत्र प्रदीपे इदमेव उच्यमानमस्ति, सतः तत्र इति अशक्यत्वात् दीर्घकृतयोः संवृतयोः उच्चारणस्य इत्यर्थः। सम्यक् वा? संवृत पश्यन्तु, दीर्घकृतः कदापि संवृतः भवितुम् अर्हति वा? तत्र न। दीर्घकृतयोः उच्चारणमेव कर्तुं न शक्नुमः, यतः दीर्घः दीर्घत्वेनैव उच्चार्यते। सः संवृतः कथं वा भवितुमर्हति? आम्। सम्यक् वा? अतः तयोः अविद्यमानत्वम् इत्यर्थः। अशक्यत्वात् दीर्घकृतयोः संवृतयोः उच्चारणस्य इत्यर्थः। दीर्घकृतयोः संवृत उच्चारणं कर्तुं न शक्यते इति कृत्वा तयोः अविद्यमानत्वम् इत्यर्थः। एतावत् स्पष्टं खलु? इदानीं पुनः आक्षेपः क्रियते। पठन्ति वा आक्षेपम्?
एवमपि कुतः एतत् तुल्यस्थानौ प्रयत्नभिन्नौ भविष्यतः न पुनः तुल्यप्रयत्नौ स्थानभिन्नौ स्याताम् ईकार ऊकारो वा इति। इदानीं तर्हि किमुक्तम् एतावता इत्युक्ते अकार आकारयोः प्रयत्नभेदात् सावर्ण्यं न सिद्ध्यति एवं खलु। यतः हा, ययोः वर्णयोः प्रयत्नं स्थानं च तुल्यं वर्तते तयोः खलु सवर्णसंज्ञा। ययोः वर्णयोः सत्यम्। प्रयत्नं स्थानं तुल्यमस्ति तयोः सवर्णसंज्ञा उच्यते इति कृत्वा तत्र तयोः सावर्ण्यं न सिद्ध्यति इति खलु भवन्तः वदन्तः सन्ति। तथा कथनं मास्तु। हा, कथं वक्तव्यं तर्हि इत्युक्ते अकार आकारयोः स्थानं तुल्यं वर्तते, सत्यं खलु। आम्, प्रयत्नः केवलं भिन्नः अस्ति। अकार सत्यम्। आकारयोः स्थानतुल्यत्वं वर्तते, परन्तु प्रयत्नतुल्यत्वं नास्ति इति कृत्वा तयोः सावर्ण्यं न सिद्ध्यति इति खलु भवन्तः वदन्ति। तथा कथनं मास्तु। अतः पूर्वपक्षी किं वदति इत्युक्ते भवन्तः कथं तत्र भवन्तः स्वीकुर्वन्तु नाम स्थानसाम्यत्वं प्रयत्नभिन्नत्वं भवतु इति वदामः। इदानीं ययोः वर्णयोः स्थानं समानं प्रयत्नः भिन्नः भिन्नः तयोः सवर्णसंज्ञा भवति इति स्वीकुर्वन्तु। आम्, स्पष्टम्। अवगतं वा। ययोः वर्णयोः स्थानं तुल्यं वर्तते परन्तु प्रयत्नः भिन्नः अस्ति तयोः सवर्णसंज्ञा इति स्वीकुर्वन्तु। परन्तु तर्हि तुल्यस्य प्रयत्नं सूत्रस्य प्रयोगः निरर्थकः भवति किल महोदये? एवं सः स्यात्, इदानीं किं एवं चेत्। सत्यम् अस्माकं मते तावत् तत् सूत्रं व्यर्थं स्यात् इति दोषः अस्ति। परन्तु सः तद् न चिन्तयति पूर्वपक्षी तु। सः किं करोति इत्युक्ते स्वयं यद् इदानीं प्रयोजनं तस्य मनसि यद् वर्तते तत् साधयितुं केवलं यत्नं करोति, तेन दोषः भवति वा न वा इति न चिन्तयति सः। तस्य अस्तु, लक्ष्यं यत् तत् सिद्ध्यति चेदलं सम्यक् वा। अतः तत् अस्तु, साधयितुं सः सूत्रं यथा कथमपि निरूपयति। अतः सः अस्तु, किं वदति इत्युक्ते प्रयत्नं यद्यपि यद्यपि प्रयत्नः भिन्नः चेदपि स्थानं समानं वर्तते इति कृत्वा ययोः वर्णयोः स्थानं समानमस्ति तयोः सवर्णसंज्ञाम् इति स्वीकुर्मः। अस्तु, अथवा अथवा ययोः प्रयत्नतुल्यत्वं वर्तते स्थानभिन्नत्वं वर्तते तयोः अपि सवर्णसंज्ञा भवति इति वदामः। इत्युक्ते किमपि एकं समानं स्यात् इति तस्य आशयः। द्वयमपि समानं भवेत् इति अस्तु, मास्तु, किमपि एकं समानं भवतु इति तस्य आशयः। एकं तु स्थानं समानं स्यात् उत प्रयत्नः वा समानः स्यात्। अस्तु, स्पष्टम्। स्पष्टम्। तर्हि इदानीम् अत्र अस्ति स्थानं तु समानं वर्तते। आम्, कथं वक्तुं शक्यते वा इदानीम् अत्र तथा कण्ठः किल, उभौ अपि हा, कण्ठः एव स्थानम्, अतः समानौ। समानम् इति कृत्वा स्थानसमानम् इति कृत्वा सवर्णसंज्ञा सिद्ध्यति। आम्, सः इदानीं किं तत्र दर्शितवान् अस्ति उदाहरणम् इत्युक्ते ईकार ऊकार इति दर्शितवान् उदाहरणं। पश्यन्तु अकारस्य किं सवर्णः ईकारः वा ऊकारः वा भवितुमर्हति वा। सवर्णः भवितुं न भवति। अकारस्य किल, न अकारः अकारस्य तु संवृतः यदि अस्ति, अकारः आम्, संवृतः न अस्ति, न ईकारः वा यदि ऊकारः वा संवृतः लभ्यते वा। नास्ति। किमर्थं नास्ति। अत्र स्थानभेदः अस्ति, प्रयत्नभेदः अपि अस्ति किल। एतौ द्वौ उभौ अपि विवृतौ, अकारः तु संवृतौ, एवं खलु। संवृतः। परन्तु तत्र ईकार ऊकारयोरपि कैश्चित् संवृतत्वं स्वीक्रियते। कथं ते कदापि कथं लोके तु न उपलभ्येते किल महोदये सत्यं तत्र संवृतत्वं। पश्यन्तु अग्रे प्रदीपे पश्यन्तु अग्रे विवृतः संवृताः अन्यत्र अर्भवसाम्नः इति कैश्चित् उच्यते। तत्र विवृतः इत्यत्र ईकार ऊकारयोः ग्रहणं भवति, यणादेशः जातः अस्ति, अतः विवृतः इति श्रूयमाणमस्ति। क्वचित् एवं पाठः श्रूयते इति कृत्वा इत्युक्ते केचित् ईकार ऊकारयोः संवृतत्वं वर्तते इति स्वीकुर्वन्ति। न सर्वैरपि स्वीक्रियते। सः एकदेशी खलु,
एकदेशी इति कृत्वा क्वचित् आम् यदुक्तं तदादाय इदानीं निरूपणं कुर्वन् अस्ति। अस्तु अस्तु केषाञ्चित् मते ईकार उकारयोः संवृतत्वं वर्तते, सम्यक् वा? तर्हि यथा अकारः संवृतः तथैव इदानीम् ईकार उकारयोरपि संवृतत्वम् अस्ति इति कृत्वा संवृतौ संवृतः दीर्घः अत्र प्राप्यते। अस्तु सम्यक् वा? तर्हि एवं वदामः इति तस्य आशयः। प्रयत्नसाम्यत्वं स्थानभिन्नत्वं सवर्णसंज्ञायाः प्रयोजकम् इत्यपि वक्तुं शक्नुमः इति तस्य आशयः इदानीम्। अस्तु तदा इदानीं यद्यपि अकार इकारयोः स्थानभेदः वर्तते चेदपि प्रयत्नतुल्यत्वम् अस्ति इति कृत्वा किं सिद्ध्यति? सावर्ण्यं सिद्ध्यति। सम्यक्? तदा आकारस्य स्थाने परन्तु इदानीं लोके इदं वाक्यं स्वीकर्तुम् अर्हं वा महोदये? स्वीकर्तुम् अर्हम् इत्युक्ते तद् केषाञ्चित् मते केवलं युक्तं, न तु सर्वेषां मते। केचित् तद्वाक्यमादाय साधयन्ति, परन्तु सर्वैरपि तद् नाङ्गीक्रियते। परन्तु यद्यपि उक्तं चेदपि निरूपणमपि कर्तव्यं किल? तदेव तद्वाक्यम् इदानीं वस्तुतः वक्तव्यं चेत् तद्वाक्यं कुत्रतनम् इत्यपि द्रष्टव्यं, तत्र किम् इत्युक्ते कः विचारः कृतः इत्यपि ज्ञातव्यं। तद् यदि ज्ञायते चेत् किमिति वयं स्पष्टं ज्ञातुं शक्नुमः। तद् मया न अवलोकितं कुत्रतनम् इति, परन्तु तद् केषाञ्चित् मतम् अस्माभिः तु तद् न स्वीक्रियते। यतः यदि अस्माभिः स्वीक्रियते चेत् दोषः एव भविष्यति तेन। सम्यक् वा? एतावदवगतं वा? तर्हि इदानीं किम्? अकारस्य स्थाने संवृतौ ईकार ऊकारौ इत्युक्ते ईकार ऊकारयोः आदेशौ स्याताम्। सम्यक् वा? अतः यदि तयोः आदेशः, तर्हि तु इष्टं रूपं साधयितुं न शक्नुमः वयम् इदानीं। वृक्षाभ्याम् इति अस्माभिः रूपं साधनीयमस्ति, परन्तु तत्र अकारः इदानीं संवृतः अस्ति इति कृत्वा तस्य संवृतः नाम तस्य इदानीं सवर्णः कः? ईकारः उत ऊकारः वा? तर्हि ईकार ऊकारयोः यदि आदेशः, तर्हि वृक्षाभ्याम् इति रूपं सिद्ध्यति वा? न सिद्ध्यति। सम्यक् वा? तर्हि तन्निवृत्त्यर्थं किं कर्तव्यम्? तन्निवृत्त्यर्थं किं कर्तव्यम्? अकारस्य विवृतत्वं वक्तव्यम् इति पूर्वपक्षिणः आशयः। स्पष्टं? पङ्क्तिं पठामि एकवारम्। एवमपि कुत एतत् तुल्यस्थानौ प्रयत्नभिन्नौ भविष्यतः। तुल्यस्थानौ प्रयत्नभिन्नौ भिन्नौ यौ तयोः सवर्णसंज्ञा भवति इति वदन्तु। न पुनः तुल्यप्रयत्नौ स्थानभिन्नौ स्याताम्, अथवा एवं वा वदन्तु। कुतः एवं न वदन्ति भवन्तः? ययोः प्रयत्नः तुल्यः परन्तु स्थानं भिन्नं, तयोः सवर्णसंज्ञा भवति इति वदन्तु। कुतः तथा न वदन्ति? ईकार ऊकारः वा इति, तदा ईकारस्य वा ऊकारस्य वा आदेशः तत्र भवितुमर्हति इत्यर्थः। स्पष्टं? स्पष्टं। प्रदीपं पठन्ति वा? एवमपीति असति विवृतत्वप्रतिज्ञाने संवृतस्य अकारस्य संवृतावेवेका एकवारम् अहं पृथक् कृत्वा पठामि महोदय। संवृतौ एव ईकारोकारौ स्तः ऋतः संवृता अन्यत्र अर्भवसाम्नः इति। कैश्चित् ईकारोकारयोः संवृतत्वस्याभ्युपगमात्। संवृतत्वस्य अभ्युपगमात् सः इदानीं तदेव साधयन्नस्ति, नाम प्रतिपकारेण तदेव उच्यमानमस्ति। यदि अकारस्य विवृतत्वं न प्रतिज्ञायते, अकारस्य विवृतोपदेशः यदि न क्रियते, तर्हि अकारः संवृतः। तर्हि तस्य संवृतस्य अकारस्य स्थाने संवृतयोः एव दीर्घकृतयोः अर्थात् ईकार ऊकारयोः तत्र प्राप्तिः स्यात्।
कथम् इति चेत् विवृतः संवृतौ अन्यत्र अर्भवसाम्नः इति वाक्येन तत्र ईकार ऊकारयोः संवृतत्वं साध्यते इति कृत्वा यः ह्रस्वः आकारः तस्य सः संवृतः अतः तस्य स्थाने आदिश्यमानः यः सः अपि संवृतः एव आदिश्यते इति चेत् ईकार ऊकारयोः आदेशः तत्र स्यात्। सम्यक् वा? तदेव वदति असति विवृतत्वप्रतिज्ञाने संवृतस्य अकारस्य संवृतावेव ईकार ऊकारौ प्राप्नुतः विवृतः संवृतौ अन्यत्र अर्भवसाम्नः इति कैश्चित् ईकार ऊकारयोः संवृतत्वस्य अभ्युपगमात् संवृतत्वं स्वीक्रियते इति कृत्वा यत्र इदानीम् अकारस्य स्थाने दीर्घस्य आदेशः तत्र ईकार ऊकारयोः आदेशः स्यात्। स्पष्टम्? अतः किं कर्तव्यम्? यः आकारः वर्तते तस्य विवृतत्वं वक्तव्यम् इति पूर्वपक्षिणः आक्षेपः। एतावत् स्पष्टमिति भावयामि। एतावत् भवतु। अस्य समाधानं श्वः पश्यामः। यदि अत्र प्रश्नाः सन्ति तर्हि प्रष्टुं शक्यन्ते, अन्यथा समापयामः। अत्र इवृतः संवृता, तत्र इवृतः इत्युक्ते ईकार ऊकारश्च एवं येन आदेशः जातः अस्ति, अतः तथा श्रूयमाणः। महालक्ष्मी भगिनी इति काचित् अत्र अस्ति वा इदानीं? आचार्य भवतां ध्वनिः न श्रूयमाणा। अद्य न आगच्छति महोदय, वर्गं न आगच्छति, अनुपस्थिता अस्ति महोदय। किमपि प्रष्टव्यं वा महोदय? मम परिचयः एव। तया ह्यः मह्यं प्रश्नः मम प्रेषितः परिचिता एव। आसीत्। अस्तु अस्तु। अतः तद् उत्तरं दातव्यमासीत्। इदानीं न शक्यते, सायङ्काले कदाचित् पश्यामः इति वक्तव्यमासीत् तावदेव। अस्तु अस्तु, अहं सन्देशं तन् वदामि। सायङ्काले अपि कक्षा अस्ति वा आचार्य? नमस्कारः। नास्ति केवलं प्रतिदिनं कक्षा अस्ति वा? न सप्ताहे दिनत्रयं कक्षाः भविष्यन्ति। अनन्तरं पुनरावर्तनार्थं पुनः नोट्स् लेखनार्थं समयः दीयते। अतः अस्तु अस्तु आचार्य। भविष्यति वा तर्हि आचार्य? श्वः एकवारं सूचयामः मातृश्री। अनन्तरं दिनत्रयमेव गणे आसीत् किल अपडेट् कुर्मः। इदानीं तु सत्यं सामान्येन 4 days इति अस्ति महोदय अस्माकं कक्षा। सत्यं पश्यामः, भवतां गणे तस्य निवेदनं कुर्मः। अधुना समापयामः मातृश्री। आं समापयामः आचार्य। समापयामः वा? आमाम्। योगेन चित्तस्पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनिर्भरम्।